श्री शिवरक्षास्तोत्रम्। अस्य श्री शिवरक्षास्तोत्र मंत्रस्य याज्ञवल्क्य ऋषिः श्री सदाशिवो देवता अनुष्टुप् छन्दः श्री सदाशिव प्रीत्यर्थं शिवरक्षास्तोत्र जपे विनियोगः। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिव रक्षां पठेन्नरः गंगाधरः शिरः पातु फालमन्ध्रेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणः घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीसरः पातु कन्धरां सितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धो विश्वधुन्धरः भुजो भुभार संहर्ता करो पातु पिनाकधृतक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिं व्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः उरो महेश्वरः पातु जानुनी जगदीश्वरः जङ्गे पातु जगत्कर्ता गुल्फो पातु गणाधिपः चरणो करुणासिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुजमाप्नुयात्। ग्रहभूतपिशाचाद्यः त्रैलोक्ये विचरन्ति ये दुरादासु पलायन्ते शिवनामाभिरक्षणात्। अभयकरनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिव रक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिव रक्षां पठेन्नरः गंगाधरः शिरः पातु फालमन्ध्रेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणः घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीसरः पातु कन्धरां सितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धो विश्वधुन्धरः भुजो भुभार संहर्ता करो पातु पिनाकधृतक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिं व्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः उरो महेश्वरः पातु जानुनी जगदीश्वरः जङ्गे पातु जगत्कर्ता गुल्फो पातु गणाधिपः चरणो करुणासिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुजमाप्नुयात्। ग्रहभूतपिशाचाद्यः त्रैलोक्ये विचरन्ति ये दुरादासु पलायन्ते शिवनामाभिरक्षणात्। अभयकरनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिव रक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। चरितं देवदेवस्य
महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकम् शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गङ्गाधरः शिरः पातु फालमन्ध्रेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणः घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीसरः पातु कन्धरां सितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धो विश्वधुन्धरः भुजो भुभारसंहर्ता करो पातु पिनाधृतक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिं व्याघ्राजिनाम्बरः शक्थिनी पातु दीनार्त शरणागतवत्सलः उरो महेश्वरः पातु जानुनी जगदीश्वरः जङ्गे पातु जगत्कर्ता गुल्फो पातु गणाधिपः चरणो करुणासिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुजमाप्नुयात् ग्रहभूतपिशाचाद्यः त्रैलोक्ये विचरन्ति ये दुरादासु पलायन्ते शिवनामाभिरक्षणात् अभयकरनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकम् शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गङ्गाधरः शिरः पातु फालमन्ध्रेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणः घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीसरः पातु कन्धरां सितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धो विश्वधुन्धरः भुजो भुभारसंहर्ता करो पातु पिनाधृतक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिं व्याघ्राजिनाम्बरः शक्थिनी पातु दीनार्त शरणागतवत्सलः उरो महेश्वरः पातु जानुनी जगदीश्वरः जङ्गे पातु जगत्कर्ता गुल्फो पातु गणाधिपः चरणो करुणासिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुजमाप्नुयात् ग्रहभूतपिशाचाद्यः त्रैलोक्ये विचरन्ति ये दुरादासु पलायन्ते शिवनामाभिरक्षणात् अभयकरनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकम् शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गङ्गाधरः शिरः पातु फालमन्ध्रेन्दुशेखरः
नयने मदनध्वंसी कर्णो सर्पविभूषणः घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीसरः पातु कन्धरांसिति कन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धो विश्वधुन्धरः भुजो भुभार संहर्ता करो पातु पिनाधृतक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिं व्याघ्राजिनाम्बरः शक्थिनी पातु दीनार्त शरणागतवत्सलः उरो महेश्वरः पातु जानुनी जगदीश्वरः जङ्गे पातु जगत्कर्ता गुल्फो पातु गणाधिपः चरणो करुणासिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुजमाप्नुयात् ग्रहभूतपिशाचाद्यः त्रैलोक्ये विचरन्ति ये दुरादासु पलायन्ते शिवनामाभिरक्षणात् अभयकरनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्रे शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकम् शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गङ्गाधरः शिरः पातु फालमन्ध्रेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणः घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीसरः पातु कन्धरांसिति कन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धो विश्वधुन्धरः भुजो भुभार संहर्ता करो पातु पिनाधृतक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिं व्याघ्राजिनाम्बरः शक्थिनी पातु दीनार्त शरणागतवत्सलः उरो महेश्वरः पातु जानुनी जगदीश्वरः जङ्गे पातु जगत्कर्ता गुल्फो पातु गणाधिपः चरणो करुणासिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुजमाप्नुयात् ग्रहभूतपिशाचाद्यः त्रैलोक्ये विचरन्ति ये दुरादासु पलायन्ते शिवनामाभिरक्षणात् अभयकरनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्रे शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकम् शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गङ्गाधरः शिरः पातु फालमन्ध्रेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणः घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीसरः पातु कन्धरांसिति कन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धो विश्वधुन्धरः भुजो भुभार संहर्ता
करो पातु पिनाकधृतक। हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटिं व्याघ्राजिनाम्बरः। शक्थिनी पातु दीनार्त शरणागतवत्सलः। उरु महेश्वरः पातु जानुनी जगदीश्वरः। जङ्गे पातु जगत्कर्ता गुल्फो पातु गणाधिपः। चरणो करुणासिन्धुः सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत्। स भुक्त्वा सकलान् कामान् शिवसायुजमाप्नुयात्। ग्रहभूतपिशाचाद्यः त्रैलोक्ये विचरन्ति ये। दुरादासु पलायन्ते शिवनामाभिरक्षणात्। अभयकरनामेदं कवचं पार्वतीपतेः। भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत्। प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। चरितं देवदेवस्य महादेवस्य पावनम्। अपारं परमोदारं चतुर्वर्गस्य साधनम्। गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकम्। शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरः शिरः पातु फालमन्ध्रेन्दुशेखरः। नयने मदनध्वंसी कर्णो सर्पविभूषणः। घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः। जिह्वां वागीसरः पातु कन्धरांसितिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्धो विश्वधुन्धरः। भुजो भुभारसंहर्ता करो पातु पिनाकधृतक। हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटिं व्याघ्राजिनाम्बरः। शक्थिनी पातु दीनार्त शरणागतवत्सलः। उरु महेश्वरः पातु जानुनी जगदीश्वरः। जङ्गे पातु जगत्कर्ता गुल्फो पातु गणाधिपः। चरणो करुणासिन्धुः सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत्। स भुक्त्वा सकलान् कामान् शिवसायुजमाप्नुयात्। ग्रहभूतपिशाचाद्यः त्रैलोक्ये विचरन्ति ये। दुरादासु पलायन्ते शिवनामाभिरक्षणात्। अभयकरनामेदं कवचं पार्वतीपतेः। भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत्। प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। चरितं देवदेवस्य महादेवस्य पावनम्। अपारं परमोदारं चतुर्वर्गस्य साधनम्। गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकम्। शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरः शिरः पातु फालमन्ध्रेन्दुशेखरः। नयने मदनध्वंसी कर्णो सर्पविभूषणः। घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः। जिह्वां वागीसरः पातु कन्धरांसितिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्धो विश्वधुन्धरः। भुजो भुभारसंहर्ता करो पातु पिनाकधृतक। हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटिं व्याघ्राजिनाम्बरः। शक्थिनी पातु दीनार्त शरणागतवत्सलः। उरु महेश्वरः पातु जानुनी जगदीश्वरः।
जङ्गे पातु जगत्कर्ता गुल्फो पातु गणाधिपः चरणो करुणासिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुजमाप्नुयात् ग्रहभूतपिशाचाद्यः त्रैलोक्ये विचरन्ति ये दुरादासु पलायन्ते शिवनामाभिरक्षणात् अभयकरनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्रे शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकम् शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गङ्गाधरः शिरः पातु फालमन्ध्रेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणः घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीसरः पातु कन्धरांसितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धो विश्वधुन्धरः भुजो भुभारसंहर्ता करो पातु पिनाकधृतक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिं व्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः उरो महेश्वरः पातु जानुनी जगदीश्वरः जङ्गे पातु जगत्कर्ता गुल्फो पातु गणाधिपः चरणो करुणासिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुजमाप्नुयात् ग्रहभूतपिशाचाद्यः त्रैलोक्ये विचरन्ति ये दुरादासु पलायन्ते शिवनामाभिरक्षणात् अभयकरनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्रे शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकम् शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गङ्गाधरः शिरः पातु फालमन्ध्रेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणः घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीसरः पातु कन्धरांसितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धो विश्वधुन्धरः भुजो भुभारसंहर्ता करो पातु पिनाकधृतक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिं व्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः उरो महेश्वरः पातु जानुनी जगदीश्वरः जङ्गे पातु जगत्कर्ता गुल्फो पातु गणाधिपः चरणो करुणासिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुजमाप्नुयात् ग्रहभूतपिशाचाद्यः
त्रैलोक्ये विचरन्ति ये दुरादासु पलायन्ते शिवनामाभिरक्षणात् अभयकरनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्रे शिवरक्षां दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। इति श्री याज्ञवल्क्यप्रोक्तं शिवरक्षास्तोत्रं सम्पूर्णम्।